चिन्तामणिगणपतिस्वामिने नमः। धूपमाघ्रापयामि। ॐ ब्रह्मणोऽस्य मुखमासीत् राहुराजन्यकृतः पूर्वदस्य द्वैस्यः पद्भ्यां श्रोत्रमाजायत। ॐ भक्त्या दीपं प्रयच्छामि देवाय परमात्मने राजिमान्नरकाघोराद्दिव्यज्योतिर्नमोऽस्तुते। पार्वतीगणपति स्वामिने नमः। साक्षात् दीपं दर्शयामि। धूपदीपानन्तरं पुनरर्घ्यं समर्पयामि। नैवेद्यम् ॐ भूर्भुवः। गणपति स्वामिने। आसीदन्तरिक्षं श्रेष्ठाभ्यो संवर्तत पद्भ्यां भूमिर्विशस्वात् लोकान् कल्पयन्। ताचूर्णेन संयुक्तं ताम्बूलं प्रतिगृह्यतां। पार्वतीचिन्तामणिगणपति स्वामिने नमः। ताम्बूलं समर्पयामि। ताम्बूलचर्वणानन्तरं पुष्पार्घ्यं समर्पयामि। नीराञ्जनम् ॐ सम्राजन्त भजाजन्त विश्रेर्याचनो गृहे स्वामिने नमः। आनन्दकर्पूरनीराजनं दर्शयामि। नीराजनान्ते हर महादेव। गणेश महाराज की जय। बालभक्त चिंतामणि गणपति स्वामी की जय। प्रणाय विद्महे समे कामां कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु। कुबेराय वै श्रवणाय महाराजाय नमः। ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्पुरो नमः। अन्तःसरति भूतेषु गुहायां विश्वमूर्तिषु तं यज्ञस्तं वषट्कारस्तमिन्द्रस्तगुं रुद्रस्तं विष्णुस्तं ब्रह्मत्वं। ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपति ब्रह्मणो ब्रह्मा शिवो मे अस्तु सदा शिवोम्। लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपां पुरां श्रीमन्मन्दकटाक्षरलब्धविभव ब्रह्मेन्द्रगङ्गाधरां तां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां। सिद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मीः सरस्वती श्रीलक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदा। पराङ्कुशौपासमभीलितस्तालाभ्यकोटिप्रतिभां त्रिनेत्रां भजेऽहमम्बां जगदीश्वरीं तां। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बिके गौरि नारायणि नमोऽस्तुते। तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। यो वेदादौ प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीलस्य यः परस्य महेश्वरः। श्री बालभक्ति चिन्तामणि गणपति स्वामिने नमः। वेदोक्त सुवर्ण मन्त्रपुष्पं समर्पयामि। यानि कानि पापानि जन्मान्तरकृतानि च तानि तानि परिणश्यन्ति प्रदक्षिणपदे पदे। पापोऽहं पापकर्माहं पापात्मा पापजन्मा। చింతామణి గణపతి స్వామినే నమః ధూపమాగ్రాపయామి. ఓం బ్రహ్మణోస్య ముఖమాసీత్ రాహురాజన్యకృతః పూర్వదస్య త్రైస్యః పద్భ్యాం గోత్రమాజాయత. ఓం भक्त्या दीपं प्रयच्छामि परमात्मने राजमान्नरकाघोरादिव्यज्योतिर्नमोऽस्तुते। पार्वतीगणपति स्वामिने नमः साक्षात् दीपं दर्शयामि। धूपदीपानन्तरं पुनरर्घ्यं समर्पयामि। नैवेद्यम् ॐ भूर्भुवः स्वः। गणपति स्वामिने आसीदन्तरिक्षं श्रेष्ठोभ्यो समवर्तत पद्भ्यां भूमिर्विशस्वात् लोकान् कल्पयन् नागवल्लीतं ताचूर्णेन संयुक्तं ताम्बूलं प्रतिगृह्यताम्। पार्वती गणपति स्वामिने नमः ताम्बूलं समर्पयामि। ताम्बूलचर्वणानन्तरं पुष्पार्घ्यं समर्पयामि। नीराञ्जनम् ॐ सम्राजन्त विराजन्त मिश्रेर्याचनो गृहे श्रीबालभक्तचिन्तामणि स्वामिने नमः आनन्दकर्पूरनीराजनं दर्शयामि। नीराजनान्ते हर महादेव गणेश महाराज की जय। बालभक्तचिन्तामणि गणपति स्वामी की जय। प्रणाय विद्महे समे कामां कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु। कुबेराय वै श्रवणाय महाराजाय नमः। ॐ तदात्मा ॐ तत्सत्यं ॐ तत्सर्वं ॐ तत्पुरो नमः। अन्तःसरति भूतेषु गुहायां विश्वमूर्तिषु तं यज्ञस्तं वषट्कारस्तमिन्द्रस्तगुं रुद्रस्तं विष्णुस्तं सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिः ब्रह्मा शिवो मे अस्तु सदा शिवों। क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपां पुरां श्रीमन्मन्दकटाक्षरलब्धविभव ब्रह्मेन्द्रगङ्गाधरां तां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां। सिद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मीः सरस्वती श्रीलक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदा। पराङ्कुशौपासमभीलिमस्ताबालाभ्यकोटिप्रतिभां त्रिनेत्रां भजेऽहमम्बां जगदीश्वरीं त्वां। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बिके गौरि नारायणि नमोऽस्तुते। तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। यो वेदादौ सर्वप्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीलस्य यः परस्य महेश्वरः। श्री बालभक्तचिन्तामणि गणपति स्वामिने नमः। वेदोक्तसुवर्ण मन्त्रपुष्पं समर्पयामि। यानि कानि पापानि जन्मान्तर्गतानि च तानि तानि परिणश्यन्ति प्रदक्षिणपदे पदे। पापोऽहं पापकर्माहं पापात्मा लोकशङ्करं निरस्तदैत्यपुञ्जरं दरेतरोदरं वरं वरे भवक्रमक्षरं। कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्कर नमस्कृतां नमस्करोमि भास्वरम् अकिञ्चनार्तिमार्जनं तिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणं नितन्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनं हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदं तमेव तं विचिन्तयामि सन्ततं महागणेश पञ्चरत्नमादरेण योन्वहं प्रजल्पति प्रभातके हृदि स्मरेन् गणेश्वरम् अरोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमभ्युवैति शोषिरा। బాలవ చింతామణి గణపతికి సురశ్రేష్టం గజవక్త్రం సురశ్రేష్టం కర్ణచామరభూషితం కర్ణచామరభూషితం పాశాంకుశధరం దేవం పాశాంకుశధరం దేవం వందేహం గణనాయకం వందేహం గణనాయకం మూషకోత్తమమారుహ్య మూషకోత్తమమారుహ్య దేవాసుర మహాహవే దేవాసుర మహాహవే ఊర్ధ్వకామాం మహావీర్యం మహావీర్యం వందేహం గణనాయకం వందేహం గణనాయకం యక్షకిన్నర గంధర్వ యక్షకిన్నర గంధర్వ సిద్ధి విద్యాధరైः సదా విద్యాధరేస్తుదా స్తూయమానాం మహాబాహుం స్తూయమానాం మహాబాహుం వందేహం గణనాయకం వందేహం గణనాయకం సర్వవిఘ్నహరం దేవం సర్వవిఘ్నహరం దేవం సర్వవిఘ్న వివర్జితం సర్వవిఘ్న వివర్జితం సర్వసిద్ధిప్రదాతారం సర్వసిద్ధిప్రదాతారం వందేహం గణనాయకం వందేహం గణనాయకం గణాష్టకమిదం పుణ్యం గణాష్టకమిదం పుణ్యం యః పఠేత్ సతతం నరः పఠే సతతం నరः సిద్ధ్యంతి సర్వకార్యాణి సిద్ధ్యంతి సర్వకార్యాణి వీర్యావాన్ ధనవాన్ భవేత్ విద్యావాన్ ధనవాన్.